नमस्कारः गुरुवर्य। भोः राम, तव मनसि कोऽपि सन्देहः अस्ति इति चिन्तयामि। आं गुरुवर्य, पृच्छ। अहं भगवद्गीतां दीर्घकालं यावत् अपठं, किन्तु मम दृष्टौ फलं न दृश्यते। एतस्य पठनेन किं प्रयोजनं, को वा लाभः? तव सन्देहः स्वाभाविकः एव। एकं कार्यं करोषि किम्? भवान् कथयतु गुरु। तत्र एकः कण्डोलः अस्ति, आनय। एतेन अस्माकं तडागात् जलमानय। एतेन कण्डूलेन गुरुवर्य? आम्। गुरुवर्य, कण्डोले जलं स्थातुं न शक्नोति। कथमपि प्रयत्नेन आनीतं जलं न तिष्ठति एव। एवम् एकेन प्रयत्नेन न भवति सर्वं। वारं वारं प्रयत्नः कर्तव्यः। भवान् पुनः प्रयत्नं कृतवान्? आं गुरुवर्य, एषः प्रयासः किं लाभकरः? जलं न तिष्ठति एव। अस्य राम, इतः पूर्वं कण्डोलः कथमासीत्, इदानीं कथमस्ति? परिवर्तनं दृश्यते वा? अवश्यं गुरुवर्य, अयं मृत्तिकायां पूर्णः आसीत्, इदानीं तु सुस्वच्छः जातः। एवमेव मनसः स्वच्छता साधनार्थम् आरम्भे पुनः पुनः गीतायाः पठनं कर्तव्यम्। गीतायां प्रत्येकं श्लोकः एकः ज्ञानराशिः। यदा मनः स्वच्छं भवति चित्तशुद्धिकारणेन, ततः गीतायाः सम्यक् फलं वयं प्राप्नुमः। धन्यवादः गुरुवर्य। इतः परं भगवद्गीतां विश्वासेन पठिष्यामि। शुभं भूयात्।